தஸ்மை முனிவராய ஸ்ரீ விஷ்ணு புராணம் அம்சம் ஒன்று அத்தியாயம் பதினைந்து திருமணம் தக்ஷனுடைய எட்டு பெண்கள் வம்சம் இவை பற்றிய ஸ்லோகங்களை இந்த அத்தியாயத்தில் பார்க்கப் போகின்றோம் ोर्भभूवातप्रजाक्षयः तपश्चरस्तु पृथिवीं प्रचेतस्सो महीरुहार्भभूवात प्रजाक्षयः नाशकन्मरुतो वातुं वृद्धं कमभवद्रुमैः दशवर्षसहस्राणि न चेकुश्चेष्टितुं प्रजाः तान् दृष्ट्वा जलनिष्क्रान्ताः सर्वे क्रुद्धा प्रचेदसः मुखेभ्यो वायुम् अग्निं च ते सृजन् जातमन्यवः उन्मूलान् तत्तान् वृक्षान् कृत्वा वायु अशोषयत् तान् अतः कोरस् तत्रा भूद्रुमसंक्षयः द्रुमक्षयम् अतो किञ्चित् शेषेषु छागिषु उपगम्याब्रवीत् एतान् राजा सोमः प्रजापतीन् कोपं यच्छत राजानः शृणुध्वं च वचो मम सन्धानं वत् करिष्यामि सह क्षितिरुहैरहं तत् न भूता च पूर्वं मया गोभिर्विवर्धिता मारिषाणामनाम्नैषा वृक्षाणाम् इति निर्मिता भार्यावोऽस्तु महाभागा ध्रुवं वंशविवर्धिनी युष्माकं तेजसोऽर्थेण मम सार्धेन तेजसः अस्याम् उत्पत्स्यते विद्वान् दक्षो नाम प्रजापतिः मम सांशेन संयुक्तो युष्मतेजो मयेन वै तेजसाग्निसमो समोभूयः प्रजासंवर्धयिष्यति कण्डुर्नाम मुनिः पूर्वम् आसीत् वेदविधाम्बरः सुरम्ये घोमती तीरे स तेपे परमम् तपः तत्क्षोभाय सुरेन्द्रेण प्रम्लोशाख्या वरप्सराः प्रयुक्ता क्षोभयामास तम् ऋषिम् क्षोभितः स तया साधम् वर्षाणाम् अधिकम् शतम् अधिष्ठन् मन्तरद्रोण्याम् विषया सक्तमानसः इदल क्षोभितस्य तया अप्रिङ्गद् क्षोभितस्य तया अप्रिङ्गर पाडवेदम् इरुक् तम् सा महाभाग गन्तुम् इच्छाम्यहम् दिवम् प्रसाद सुमुखो ब्रह्मन् अनुज्ञाम् धातुम् अर्हसि तयैवम् उक्तसमुनिः तस्याम् आसक्तमानसः दिनानि कतिचित् भद्रे स्थीयताम् इत्यभाषत एवं ततस्तेन साघ्रं वर्षशतं पुनः बुबुजे विषयां स्तन्वि तेन साकं महात्मनाः अनुज्ञां देहि भगवन् व्रजामि त्रिदशालयम् उक्तस्ततेति स पुनः स्ययतां इत्य् भाष्यत पुनर्गते वर्षसदी साधिकेसा शुभनना यामित्याह दिवं ब्रह्मन् प्रणयस्मितशोभनम उक्तस्तयैवम समुणिहि उपकुह्याग् देखशनम् इहास्यतां क्षणं सुभृ चिरकालं गमिष्यसि इذల इहास्यतां क बदला प्राहास्यतां அப்படிங்கற பாடபேதம் இருக்கு सा क्रीडमाना शुश्रोणी सहते नरशिना पुनः शतद्वयम् किञ्चित ऊनम वशनां अंगतिष्टत गमनाय महाभाग देवराजनिवेशनं प्रुक्तप्रुक्तस्तया तन्द्या स्थीयतामित्यभाषत इद् देवराजनिवेशनं क बदला देवराजनिषेतनं அப்படிங்கற ಪದபீദം तस्य शापभयाद्भीता दाक्षिण्येन च दक्षिणा प्रणयभङ्गार्ति वेदिनी न जगौ मुनिम् तया चरमतस्तस्य परमर्षेरहर्निशं नवं नवम् अभूत्प्रेम मन्मताविष्टचेतसः एकधा तु द्वरा युक्तो निश्चक्रामोटजान्मुनिः निष्क्रामन्तं च कुत्रेति गम्यते प्रागसा शुभा इत्युक्तः स तया प्राह परिवृत्तमहः शुभे सन्ध्योपास्तिम् करिष्यामि क्रियालोपोऽन्यथा भवेत् ततः प्रहस्य सुदती तम् सा प्राह महामुनिम् किमद्य सर्वधर्मज्ञ परिवृत्तमहस्तव बहूनाम् विप्रवर्षाणाम् परिवृत्तमहस्तव मुनिर्वाच प्रास्त्वम् आगता भद्रे नदीतीरं शुभं मया दृष्टासि तन्वङ्गि प्रविष्टासि ममाश्रमम् इयं च वर्तते सन्ध्या परिणाममहर्गतम् उपहासः किमर्थोऽयं सद्भावः कथ्यतां मम प्रහයාගතා ්‍රමන් साం ඒ න්න කෂ නව ्य ලය ගතා दශධනත ලන ्य ල බදල ත කද्य ය अర පබද සම්‍ර තා පक्ष යक्षනම් ක्यතා බීරග కල त्वया मे रमतः सह प्रम्लोच्च उवाच सप्तोत्तरान्यतीतानि नववर्षशतानि ते माषाश्चिरुवाच सत्यं भीरुवतस्येतत् परिहासो दिनं शुभे दिनमेकम् अहं मन्ये त्वया साधमिहासितं प्रम्लोच्च उवाच वदिष्यामनृतं ब्रह्मन् कथम् अत्र तवान्ति विशेषेनाद्य भवता पृष्टा मार्गानुवर्तिना सोम उवाच निशम्य तत्पचुत्यं स मुनिरृपन दिग्दिग् माम् निनिन्दात्मानमात्मना मुनिर्भुवाच तपांसि मम नष्टानि धनम् अतो विवेकत्वेनापि योषिन्मोहाय निर्मिता इति हतो विवेकः बदल कृतो विवेकः अपिङ्ग पाठभेदम् इरुक उर्मिषड्कादिकं ब्रह्म येयम् आत्मजयेन मे मतिरेषा कृता येन दिक्तं कामं महाग्रहं व्रतानि वेदवेद्याप्ति कारणान्यखिलानि च पहृतानि मे विनिन्द्ये तं समत्मानम् आत्मना ताम् अप्सरसम् आसीनाम् इदं वचनमब्रवीत् गच्छपापे यथा कामं यत्कार्यं तत् त्वया देवराजस्य मत्क्षोभं कुर्वन्त्याभावचेष्टितैः न करोम्यहं भस्म क्रोधीव्रेण सताम सप्तपदम मैत्रम उचितो हम त्वया सह अथवा तव को दोष है किं वा कुप्याम यहम तव ममैव दोषो निदराम येनाहम अजितेन्द्रियः इदल दोषो निदराम के बदला दोषो दोषोदितराम अपनीने சொல்லி ஒரு பாடவேதம் இருக்கு यया चक्रप्रियार्तिन्या कृतो मे तपसो व्ययः द्वया दिग्द्व महामोह मंजूषां सुजुगुप्सिताम् इदिले 43 अद இரண்டாவது வரிले दिग्द्वम அப்படிங்கிறதுக்கு பதிலா दिक्तम அப்படிங்கிற പാഠവേദം இருக்கு सोमवाच याबत् कित्तम सविप्रर्षी ताम भवीती जला साबबुवाती बीपतखु प्रवीपमानां स्विन्न घात्रलतां सति गच्छ कच्छेति सक्रोधं उवाच मुनि सत्तमह दलस्विन्नगात्रलतां बदला किन्नकात्रलतां அப்படிங்கற பாடம் வீதம் இருக்கு सा तोनिर्बक्षितातेन विनिश्क्रम्य तदाश्रामात आकाशघामिनी स्वेदं ममारज्यतरुपल्लवैः मा निर्मितर्माणा घात्राणि वै वृक्षात् वृक्षं ययौ भाला गर्भस् देहे समाहितः निर्जगामचरोमाञ्चस्वेदरूपी तदङ्गतः तं वृक्षा जगृहुर्गर्भं एकं चक्रे तु मारुतः मया चाप्यायितो गोपिः स तथा ववृदेशैः वृक्षाग्रगर्भसम्भूता

सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्द नमः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः श्रीमते निगमान्तमहासिकाय नमः